ॐ वसुदेवसुतं देवं कंसचाणोरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् अतशीपुष्पसङ्कासं हारनूपुरुशोभितं रत्नकङ्कणकेयूरम् कृष्णं वन्दे जगद्गुरुं कुटीलालकसंयुक्तं पूर्णचन्द्रनिभाननं विलसत्कुण्डलाधारं कृष्णं वन्दे जगद्गुरुं मन्दारगन्धसंयुक्तं चारुहासं चतुर्भुजं बर्हिपिच्छावचूडाङ्गम् कृष्णं वन्दे जगद्गुरुम् उत्फुल्लपद्मपत्राक्षं नीलजीमूतसन्निभं यादवानां शिरोरत्नं कृष्णं वन्दे जगद्गुरुं रुक्मिणिकेणिसंयुक्तं पीताम्बरसुशोभितम् अवाप्त तुलसीगन्धम् कृष्णं वन्दे जगद्गुरुं गोपिकानां कुचद्वन्द कुङ्कुमाक्तिव सक्षसं श्रीनिकेतं कृष्णं वन्दे जगद्गुरुं श्रीवत्साकं महोरस्कं वनमालाविराजितं, विराजितं शङ्खचक्रं धरं कृष्णं वन्दे जगद्गुरुं कृष्णाष्टकमिदं पुण्यं प्रातरुत्थाय यः पठेत् कोटिजन्म कृतं पापं स्मरणेन विनश्यति